इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्याः वार्ताः। पश्चिम बंगाले दुरापादितायां रेल दुर्घटनायां रेल विभागस्य अधिकारित्रयं समेत्य अष्टौ जनाः मृत्युम् उपगताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना रेल दुर्घटनायां गभीरं दुःखं प्रकटितम्। प्रधानमन्त्री राष्ट्रिय सहाय्य कोषात् प्रत्येकं मृतकस्य परिजनेभ्यः 10 लक्ष रूप्यकाणि प्रदास्यन्ते। केन्द्रीय गृहमन्त्री अमितशाहः नवदिल्ल्यां मणिपुर सुरक्षा स्थितिं समीक्षितुम् उच्चस्तरीयोपवेशनस्य अध्यक्षतां करोत्। भारत अमेरिकयोः मध्ये द्वितीयं वार्षिकम् उदीयमान प्रौद्योगिकी सम्बद्धम् उपवेशनं नवदिल्ल्यां प्रचलति। जम्मूकश्मीरस्य बांदीपुरा जनपदस्य अरगाम क्षेत्रे अद्य सुरक्षाबलैः सह संघर्षे एकः आतंकवादी मारितः। ईद उल अजहा पर्व अद्य देशस्य पृथक पृथक भागेषु परम्परापूर्वकं परिपाल्यते। अपि च 20-प्रति20 क्रिकेट प्रतिस्पर्धायां अद्य न्यूजीलैंड दलं पापुआ न्यूगिनी दलं सम्मुखी करिष्यति। इदानीं वार्ताः विशदीकृत्य। पश्चिम बंगाले दुरापादितायां रेल दुर्घटनायां रेल विभागस्य अधिकारित्रयं समेत्य अष्टौ जनाः मृत्युम् उपगताः। रेलवे बोर्ड इत्यस्य अध्यक्षा जया वर्मा राजधान्यां नवदिल्ल्यां वार्ताहर सम्मेलने उक्तवती यत् सहायोद्धार कार्यं सम्पन्नम्। अस्यां दुर्घटनायां आहत्य 50 जनाः मृत्युम् उपगताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना रेल दुर्घटनायां गभीरं दुःखं प्रकटितं। सामाजिक संचार पटले प्रधानमन्त्री अलिखत् यत् पश्चिम बंगाले दुरापादिता इयं रेल दुर्घटना दुःखावह विद्यते। अमुना मृतकाणां परिजनान् प्रति संवेदना व्यक्तीकृता। प्रधानमन्त्रिणा व्रणितानां शीघ्र स्वस्थ लाभस्य कामना कृता। श्रीमोदिना रेल विभागस्य अधिकारिभिः सह संवादं विधाय स्थितिः परिज्ञाता। रेलमन्त्री अश्विनी वैष्णवः अवोचत् यत् प्रधानमन्त्री राष्ट्रिय सहाय्य कोषात् प्रत्येकं मृतकस्य परिजनेभ्यः 10 लक्ष रूप्यकाणां प्रत्येकं गभीरतया व्रणितेभ्यः 2.5 लक्ष रूप्यकाणां अथ च प्रत्येकं सामान्यतया व्रणितेभ्यः च 50,000 रूप्यकाणि प्रदास्यन्ते। अत्रांतरे राष्ट्रपतिः द्रौपदी मुर्मुः रेल दुर्घटनायां दुःखं प्रकटितवती। एकस्मिन् सामाजिक संचारपटले तया लिखितं यत् रेल दुर्घटनायां जनहानिः कष्टप्रदा विद्यते। पश्चिम बंगाल राज्यस्य रंगपानी रेलवे सन्धिस्थानकं समीपं रेल दुर्घटनायाः अनन्तरं बारसोई न्यू जलपाईगुड़ी रेलखण्डे रेल सेवापि प्रभाविता जाता। कटिहारस्य मंडल रेल प्रबंधकः सुरेंद्र कुमारः अवोचत् यत् दुर्घटनेयम् अनुभागस्य अधुगत पट्टिकायाम् उत्पन्ना। दुर्घटनाम् अभिलक्ष्य वंदे भारत एक्सप्रेस डिब्रुगढ़ नई दिल्ली राजधानी एक्सप्रेस रेलयानानि समेत्य 9 रेलयानानां मार्गाः परिवर्तिताः। जनानां सहायार्थं पृथक पृथक क्षेत्रेषु सहाय्य पटलानि अपि संस्थापितानि। कंचनजंघा रेलयान संबद्धः दूरभाष क्रमांकः वर्तते 0-33-2-3-5-0-8-7-9-4-0-33-2-3-8-3-3-3-2-6 इति। जलप्लाव प्रभावितस्य सिक्किमस्य मंगन जनपदस्य चुंगथांग क्षेत्रे अवरुद्धान पर्यटकान् निष्कासितुं सहायकार्यं अद्य पुनः आरब्धम्। मंगनस्य जनपदाधिकारी हेमकुमार छेत्री आकाशवाण्याः वार्ताः प्रभागम् अवोचत् यत् अवरुद्धान् पर्यटकान् प्रभावितक्षेत्रेभ्यः निष्कास्य राजधान्यां गंगटोक नगर्यां प्रापणम् आरब्धम्। प्रतिकूलेन ऋतुचक्रकारणेन पर्यटकाः वायवीयमार्गेण प्रत्यानेतुं न शक्यन्ते।
मंगन जनपदस्य लाचुंग चुंगथांग क्षेत्रयोः अवरुद्धान 2000 पर्यटकान् निष्कासितुं दिनद्वयात् प्रयासाः विधीयन्ते। अत्रांतरे राज्ये अनवरत वृष्टया भूस्खलनेन च इदानीं यावत् 9 जनाः मृताः। प्रबलवृष्ट्या राज्यस्य प्रमुखमार्गाः क्षतिग्रस्ताः सन्ति। सीमा सड़क संगठन इत्येतत् प्रभावित क्षेत्रेषु पथ संपर्कं साधितुं प्रयासान् विदधाति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ आन् एआईआर इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमितशाहः नवदिल्ल्यां मणिपुरसुरक्षास्थितिं समीक्षितुम् उच्चस्तरीयोपवेशनस्य अध्यक्षताम् अकरोत्। केन्द्रीय गृहसचिवः अजयभल्लाः, आसूचनाभिकरणप्रमुखः तपनडेका, थलसेनाध्यक्षः जनरल मनोजपाण्डेः, मणिपुरस्य आरक्षीमहानिदेशकः राजीवसिंहः, अन्ये च वरिष्ठाधिकारिणः उपस्थिताः आसन्। ह्यः केन्द्रीय गृहमन्त्रिणा अमितशाहेन जम्मू कश्मीरस्य सुरक्षास्थितिम् अथ च अमरनाथयात्रायाः सज्जतां समीक्षितुम् एकमुच्चस्तरीयोपवेशनं विहितम्। भारत अमेरिकयोः मध्ये द्वितीयं वार्षिकम् उदीयमान प्रौद्योगिकी सम्बद्धम् उपवेशनं नवदिल्ल्यां प्रचलति। अस्मिन् उपवेशने राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभालः, विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः, अमेरिकायाः राष्ट्रीय सुरक्षा परामर्शदः जैक सुलिवन इत्येते उपस्थिताः सन्ति। उभयोः पक्षयोः मिथः व्यापक द्विपक्षीय क्षेत्रीय वैश्विक प्रकरणेषु विशिष्ट चर्चा विधीयते। जम्मू कश्मीरस्य बांदीपुरा जनपदस्य अरगाम क्षेत्रे अद्य सुरक्षाबलैः सह संघर्षे आतंकियोके मारितः। आरक्ष्याधिकारीणाम् अनुसारम् अस्मिन् क्षेत्रे आतंकवादीनां निगूढनस्य सूचनाधारेण सेनया, केन्द्रीय रक्षितारक्षिबलेन, जम्मू कश्मीर आरक्षिबलेन च अरगाम इत्यत्र संयुक्ताभियानं प्रचालितम्। सुरक्षाबलानां संयुक्तदलं यदा संदिग्धस्थलम् उपगतं तदैव निगूढातंकवादिभिः अनारतं गोलिकाप्रहारं आरब्धम्। सुरक्षाबलानां प्रत्युत्तरे एकः आतंकवादी मारितः। अन्तिमवार्ता लेखनसमयं प्राप्तं यावत् अयं संघर्षः प्रवर्तितो वर्तते। वृत्तचित्र लघुकथा चित्र संजीवन चलचित्रेभ्यः 18वां मुंबई अंतर्राष्ट्रीय चलचित्र महोत्सवः समारब्धः। अद्य तृतीये दिवसे माय फादर, वी शुड ऑल बी फ्यूचरिस्ट, लाइफ इन लूम, पुकार, शांति इनसाइड आउट टू इत्यादीनि चलचित्राणि प्रदर्शितानि। प्रातः अनलॉकिंग द फोर्स चैनलिंग डॉक्यूमेंट्री फिल्म्स टू ड्राइव सोशल चेंज इत्यनेन शीर्षकेण एका विशेषज्ञैः युता चर्चा समायोजिता। एतस्मिन् सत्रे भारतीय निदेशकः डॉक्टर तालकाडू श्रीनिवासय्या नागभरणः अपि च राष्ट्रीय चलचित्र विकास निगमस्य NFD इत्येतस्य महाप्रबंधकः डी रामकृष्णः च भागं स्वीकृतवन्तौ। षड्दिवसीय महोत्सवस्यास्य समापनम् 21 दिनांके भविष्यति। प्रधानमंत्री नरेन्द्र मोदी श्वः उत्तर प्रदेशस्य वाराणसी नगर्यां प्रधानमंत्री किसान सम्मान निधि योजनान्तर्गतं 20,000 कोटि रूप्यकाणां 17वां देयराशिं प्रसारयिष्यति। देयराशेः धनं प्रत्यक्षतया 26,00,009 कोटिः लाभार्थी कृषकाणां वित्तकोषेषु सम्प्रेषयिष्यति। एतस्मिन् कार्यक्रमावधौ श्रीमोदी स्वयं सहाय समूहानां 30,000+ महिलाभ्यः कृषि सखी इत्यस्यान्तर्गतं प्रमाणपत्राण्यपि वितरिष्यति। ईद उल अजहा पर्व अद्य देशस्य पृथक् पृथक् भागेषु परम्परापूर्वकं परिपाल्यते। श्रद्धालवः प्रातःकालादेव नमाज प्रार्थनायै ईदगाहेषु नवदिल्ल्यां प्रमुखोत्सवः अयं जामा मस्जिद इत्येतेषु स्थलेषु समायोज्यते। 20-20 क्रिकेट प्रतिस्पर्धायाम् अद्य न्यूजीलैंड दलं पापुआ न्यूगिली दलं
सम्मुखीकरिष्यति। प्रतिस्पर्धायाः प्रसारणम् अष्टवादनो भविष्यति इति वार्ताः।